कृष्णद्वैपायनाच्चैव प्रसूतिर्वरदानजा धृतराष्ट्रस्य पाण्डोश्च पाण्डवानाञ्च सम्भवा वारणावतयात्रा च मन्त्रो दुर्योधनस्य च विदुरस्य च वाक्येन सुरङ्गोपक्रमक्रिया पाण्डवानां वने घोरे हिडिम्बायाश्च दर्शनं घटोत्कचस्य चोत्पत्तिरत्रैव परिकीर्तिता अज्ञातचर्या पाण्डूनां वासो ब्राह्मणवेश्मनि पकस्य निधनञ्चैव नागराणाञ्च विस्मयः अङ्गारपर्णन्निर्जित्य गङ्गाकूलेऽर्जुनस्तदा भ्रातृभिः सहितः सर्वैः पाञ्चालानभितो ययौ तापत्यमथ वासिष्ठम् और्वं चाख्यानमुत्तमम् पञ्चेन्द्राणामुपाख्यानम् अत्रैवाद्भुतमुच्यते पञ्चानामेकपत्नीत्वे विमर्शो द्रुपदस्य च द्रौपद्यादेव विहितो विवाहश्चाप्यमानुषः विदुरस्य च सम्प्राप्तिर्दर्शनं केशवस्य च खाण्डवप्रस्थवासश्च तथा राज्यार्धशासनं नारदस्याज्ञया चैव द्रौपद्यः समयक्रिया सुन्दोपसुन्दयोस्तत्र उपाख्यानं प्रकीर्तितम् पार्थस्य वनवासश्च उलूप्यापथि सङ्गमः पुण्यतीर्थानुसंयानां बभ्रुवाहनजन्म च द्वारकायां सुभद्रा च कामयानेन कामिनी वासुदेवस्यानुमते प्राप्ता चैव किरीटिना हरणं गृह्यसम्प्राप्ते कृष्णे देवकी नन्दने सम्प्राप्तिश्चक्रधनुषो खाण्डवस्य च दाहनम् अभिमन्युः सुभद्रायां जन्मचोत्तमतेजसः मयस्य मोक्षो ज्वालनात् भुजङ्गस्य च मोक्षणम् महर्षेर्मन्दपालस्य शार्ङ्ग्यान्तनयसम्भवः इत्येतदादिपर्वोक्तं प्रथमं बहुविस्तरम् अध्यायानांशते द्वे तु सङ्ख्याते परमर्षिणा अष्टादशैव चाध्याया व्यासेनोत्तमतेजसा सप्तश्लोकसहस्राणि तथा नवशतानि च श्लोकाश्च चतुराशीतिर् दुरुष्टो ग्रन्थो महात्मना द्वितीयं तु सभापर्व बहुवृत्तान्तमुच्यते सभाक्रियपाण्डवानां किङ्कराणाञ्च दर्शनं लोकपालसभाख्यानं नारदाद्देवदर्शनात् राजसूयश्च चारम्भो जरासन्धवधस्तथा गिरिव्रजे निरुत्थानां
राज्ञां कृष्णेन मोक्षणम् राजसूये घसंवादे शिशुपालवधस्तथा यज्ञे विभूतिं तान् दृष्ट्वा दुःखामर्षान्वितस्य च दुर्योधनस्यावहासो भीमेन च सभातले यत्रास्य मन्युरुद्भूतो येन द्योतमकारयत् यत्र धर्मसुतं द्योते शकुनिः कित्ति वोजयत् यत्र द्योतार्णवे मग्नान् द्रौपदीनौरिवार्णवात् तारयामास तांस्तीर्णान् ज्ञात्वा दुर्योधनो नृपः पुनरेव ततो द्यूते समाह्वयत पाण्डवान् एतत् सर्वं सभापर्व समाख्यातं महात्मना अध्यायः सप्ततिर्ण्येयास्तथा द्वौ चात्र संख्यया श्लोकानां द्वे सहस्रे तु पञ्चश्लोकशतानि च श्लोकाश्चैकादशज्ञेया पर्वण्यस्मिन् प्रकीर्तिताः अतः परं तृतीयन्तो ज्ञेयमारण्यकं महत् पौरानुगमनं चैव धर्मपुत्रस्य धीमतः वृष्णीनामागमो यत्र पाञ्चालानां च सर्वशः यत्र सौभवदाख्यानं किर्मीरवध एव च अस्त्रहेतोर्विवासश्च पार्थस्यामिततेजसः महादेवेन युद्धं च किरातवपुषा सह दर्शनं लोकपालानां स्वर्गारोहणमेव च दर्शनं बृहदश्वस्य महर्षेर्भावितात्मना युधिष्ठिरस्य चार्तस्य व्यसने परिदेवनं नलोपाख्यानमत्रैव धर्मिष्ठं करुणोदयं दमयन्त्याः स्थितिर्यत्र नलस्य व्यसनागमे वनवासगतानां च पाण्डवानां महात्मनां स्वर्गे प्रवृत्तिराख्याता लोमशेनार्जुनस्य वै तीर्थयात्रा तथैवात्र पाण्डवानां महात्मनां जटासुरस्य तत्रैव वधः समुपवर्ण्यते नियुक्तो भीमसेनश्च द्रौपद्या गन्धमादने यत्र मन्दारपुष्पार्थं नलिनीं तामधर्षयत् यत्रास्य सुमहत्युद्धम् अभवत् सह राक्षसैः यक्षैश्चापि महावीर्यैर्मणिमत्प्रमुखैस्तथा आगस्त्यमपि चाख्यानं यत्
द्रवातापि भक्षणम् लोपामुद्राभिगमनम् अपत्यार्थमृषेरपि ततश्येन कपोतीयम् उपाख्यानमनन्तरम् इन्द्रोऽग्निर्यत्र धर्मश्च अजिज्ञासं शिविन्नृपम् ऋष्यशृङ्गस्य चरितं कौमारब्रह्मचारिणः जामदग्न्यस्य रामस्य चरितं भूरि तेजसः कार्तवीर्यवधो यत्र हैहयानाञ्च वर्ण्यते सौकन्यमपि चाख्यानं च वनो यत्र भार्गव शर्यति यज्ञेनासत्यौ कृतवान् सोमपीथिनौ ताभ्यां च यत्र स मुनिर् यौवनं प्रतिपादितः अतः परं निबोधेनम् जन्तुपाख्यानमत्रैव यत्र पुत्रेण सोमकः पुत्रार्थमयजत् राजा लेभे पुत्रशतं च स अष्टावक्रीयमत्रैव विवादे यत्र बन्दिनं विजित्य सागरं प्राप्तम् पितरं लब्धवान् ऋषिः अवाप्य दिव्यान्यस्त्राणि गुर्वर्थे सव्यसाचिना निवातकवचैर्युद्धम् हिरण्यपुरवासिभिः समागमश्च पार्थस्य भ्रातृभिर्गन्धमादने घोषयात्रा च गन्धर्वैर्यत्र युद्धं किरीटिना पुनरागमनं चैव तेषां द्वैतवनं सह जयद्रथेनापहारो द्रौपद्याश्चाश्रमान्तरात् यत्रै नमन्वयाद् भीमो वायुद्वेगसमोजवे अतः परं निबोधेदं वैराटं पर्वविस्तरं विराटनगरं गत्वा श्मशाने विपुलां शमीं दृष्ट्वा सन्निधधुस्तत्र पाण्डवा आयुधान्युता यत्र प्रविश्य नगरं छद्मभिर्न्यवसन्तते दुरात्मनो वधो यत्र कीचकस्य भृकोदरात् गोग्रहे यत्र पार्थेन निर्जितः कुरवो युधि गोधनं चैव विराटस्य मोक्षितं यत्र पाण्डवैः विराटेनोत्तरा दत्ता स्नुषा यत्र किरीटिना अभिमन्युं सुमुत्तिश्य सौभद्रमरिघातिनं चतुर्थमेतद्विपुलं वैराटं पर्ववर्णितम् अत्रापि परिसङ्ख्यातम् अध्यायानां महात्मना सप्तषष्टिरथो पूर्णा श्लोकाग्रमपि मे शृणु श्लोकानां द्वे सहस्रे तु श्लोकाः पञ्चाशदेव तु पर्वण्यस्मिन् समाख्याता सङ्ख्याया परमर्षिणा उद्योगपर्व विज्ञेयम् पञ्चमं शृण्वतः परम् उप
पल्लुवे निविष्टेषु पांडवेषु जिगीषया दुर्योधनोर्जुनश्चैव वासुदेवमुपस्थितौ साहाय्यमस्मिन् समरे भवान्नौ कर्तुमर्हति इत्युक्ते वचने कृष्ण यत्रोवाच महामते अयोध्यमानमात्मानं मन्त्रिणं पुरुषर्षभौ अक्षौहिणीं वा सैन्यस्य कस्य वा किं ददाम्यहं वव्रे दुर्योधनः सैन्यं मन्दात्मा यत्र दुर्मति अयोध्यमानं सचिवम् ब्रवे कृष्णं धनञ्जय सञ्जयं प्रेषयामास क्षमार्थं पाण्डवान् प्रति यत्र दूतं महाराजो धृतराष्ट्रः प्रतापवान् श्रुत्वा च पाण्डवान्यत्र वासुदेवपुरोगमान् प्रजागरः सम्प्रजज्ञे धृतराष्ट्रस्य चिन्तया विदुरो यत्र वाक्यानि विचित्राणि हितानि च श्रावयामास राजानन् धृतराष्ट्रं मनीषिणं तथा सनत्सुजातेन यत्राध्यात्ममुनुत्तमम् मनस्तापान्वितो राजा श्रावितः शोकलालसः प्रभाते राजसमितौ सञ्जयो यत्र चाभिभौः एकात्म्यं वासुदेवस्य प्रोक्तवानर्जुनस्य च यत्र कृष्णो दयापन्नः सन्धिमिच्छन्महाशया स्वयमागच्छमं कर्तुं नगरं नागसाह्वयं प्रत्याख्यानं च कृष्णस्य राज्ञा दुर्योधनेन वै क्षमार्थं याचमानस्य पक्षयोरुभयोर्हितं कर्णदुर्योधनादीनां दुष्टं विज्ञाय मन्त्रितं योगेश्वरत्वं कृष्णेन यत्र राजसुदर्शितं प्रथमारोप्य कृष्णेन यत्र कर्णोऽनुमन्त्रितः उपायपूर्वं शौण्डीर्यात् प्रत्याख्यातश्च तेन सह ततश्चाप्यभिनिर्यात्रा प्रथाश्वनरदन्तिनां नगराद्धास्ति न पुरात् बलसङ्ख्यानमेव च यत्र राज्ञा उलोकस्य प्रेषणं पाण्डवान् प्रति श्वोभाविनि महायुद्धे दूत्येन क्रूरवादिना रथातिरथसङ्ख्यानम् अम्बुपाख्यानमेव च एतत्सु बहुवृत्तान्तम् पञ्चमं पर्व भारते उद्योगपर्व निर्दिष्टम् सन्धिविग्रह संश्रितम् अध्यायसङ्ख्यया त्वत्र षडशीतिशतं स्मृतं
श्लोकानां षट् सहस्राणि तावन्त्येव शतानि च श्लोकाश्च नवतिः प्रोक्तास्तथैवाष्टौ महात्मना व्यासेनोदारमतिना पर्वण्यस्मिंस्तपोधनाः अत ऊर्ध्वं विचित्रार्थं भीष्मपर्व प्रचक्षते जम्बूखण्डविनिर्माणं यत्रोक्तं सञ्जयेनः यत्र युद्धमभूत् घोरं दशाहान्यतिदारुणं यत्र यौधिष्ठिरं सैन्यं विषादमगमत् परं कश्मलं यत्र पार्थस्य वासुदेव महामते मोहजं नाशयामास हेतुभिर्मोक्षदर्शनैः शिखण्डिनं पुरस्कृत्य यत्र पार्थो महाधनो विनिघ्नन्निशितैर्बाणै रथाद्भीष्मपातयत्।